प्रधानमंत्री नरेन्द्र मोदी अद्य झारखण्डस्य देवघरे विभिन्नानां विकास परियोजनानां लोकार्पणं शिलान्यासं च करिष्यति। देवघरे नवनिर्मितस्य अन्ताराष्ट्रिय विमानपत्तन स्थलस्य अपि उद्घाटनं करिष्यति। एकां जनसभां चापि संबोधयिष्यति। देशस्य नैकेषु स्थलेषु वृष्टिजलप्लवस्य दुस्थितयः। गुजरात महाराष्ट्र तेलंगाना मध्यप्रदेशैः साकं नैकेषु प्रदेशेषु लक्षाधिकाः जनाः दुष्प्रभाविताः। महाराष्ट्रस्य मुख्यमंत्रिणा गढ़चिरौली क्षेत्रे जलप्लवस्य स्थितिः निरीक्षिता। तत्रैव असम प्रदेशे जलप्लवे न्यूनता। भारतीय आरक्षिकोषेण अन्ताराष्ट्रिय व्यापारे रूप्यकाणां सन्निवेशाय नूतन दिङ्निर्देशाः प्रख्यापिताः। केन्द्रीयाधिकोषेण सोमवासरे विज्ञप्त्या सूचितं यत् देयकायात निर्यात इत्येतेषां सन्निवेशाय रूप्यकेषु वित्तदानाय अनुमतिः प्रदत्ता। श्रीलंकायां जुलाई मासस्य 20 तिथौ राष्ट्रपतिपदाय निर्वाचनम्। सर्वसम्मत्या सुनिश्चितं यत् साजित प्रेमदासा अंतरिम राष्ट्रपतिपदाय नामांकनं करिष्यति। सितंबर मासस्य 5 तिथौ ब्रिटेन देशस्य नूतन प्रधानमन्त्रिणः घोषणा भविष्यति। प्रधानमन्त्रिपदस्य कृते 11 जनैः स्वीयाभ्यर्थना प्रस्तुता। भारत इंग्लैंड देशयोर्मध्ये अद्यारभ्य त्रयाणां द्वन्द्वानां एकदिवसीय श्रृंखला प्रारप्स्यते। द्वयोर्दलयोर्मध्ये प्रथमः द्वन्द्वः ओवल नगरे क्रीडिष्यते। अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य झारखण्डस्य देवघरे विभिन्नानां विकास परियोजनानां लोकार्पणं शिलान्यासं च करिष्यति। एतासु परियोजनासु 16,000 कोटितः अपि अधिकराशेः व्ययः नियतः अस्ति। परियोजना निर्माणेन तत्र आधारभूत संरचनायाः विकासे सुदृढता आपादयिष्यते। अथ एतस्मिन् क्षेत्रे जीवनं सरलं कर्तुं प्रोत्साहनं प्राप्स्यते। एतस्मिन् क्षेत्रे सामाजिकार्थिक समृद्धेः सुदृढीकरणे अपि सहायता भविष्यति। एतदतिरिच्य प्रधानमंत्री अद्य देवघरे नवनिर्मितस्य अन्ताराष्ट्रिय विमानपत्तनस्य अपि उद्घाटनं करिष्यति। 400 कोटितः अपि अधिकमूल्यव्ययेन विमानपत्तनमिदं निर्मितमस्ति। एतद्द्वारा देवघरस्थितं बाबा वैद्यनाथ धाम मन्दिरं गम्यमानेभ्यः श्रद्धालुभ्यः पर्यटकेभ्यश्च साक्षात् विमानसेवा उपलब्धा भविष्यति। प्रधानमंत्री बाबा वैद्यनाथ धाम मन्दिरे पूजार्चनाम् अपि विधास्यति। धार्मिक पर्यटनं प्रोत्साहयितुं तत्र पर्यटन मन्त्रालयस्य प्रसादम् इति योजनायाः अन्तर्गतं स्वीकृतस्य बाबा वैद्यनाथ धाम मन्दिरक्षेत्रपरकस्य विकासस्य अपि उद्घाटनं करिष्यति। एतस्यां परियोजनायां 2,000 क्षमतायुतस्य विशाल तीर्थमण्डलितीति बृहत् प्रकोष्ठस्य विकासः अथ शिवगंगा सरोवरस्य पुनर्विकासः अपि सम्मिलितः अस्ति। अनन्तरं श्रीमोदी देवघर महाविद्यालयस्य प्रांगणे एकां जनसभाम् अपि सम्बोधयिष्यति। प्रधानमंत्री अद्य सायं पटनायां बिहार विधानसभायाः शताब्द समारोहस्य समापन कार्यक्रमम् अपि सम्बोधयिष्यति। एतस्मिन् अवधौ प्रधानमंत्री शताब्द स्मृति स्तंभम् उद्घाटयिष्यति यत् हि बिहार विधानसभायाः शतवर्ष पूर्त्यवसरे निर्मितमस्ति। अत्रावसरे श्रीमोदी विधानसभा संग्रहालयस्य शिलान्यासं करिष्यति। एतस्य संग्रहालयस्य विभिन्नासु दीर्घासु बिहारे लोकतंत्र इतिहासः अथ च वर्तमान नागरिक संरचनायाः विकासः प्रदर्शयिष्यते। सहैव प्रधानमन्त्रीवर्यः विधानसभायाः अतिथिगृहस्य शिलान्यासं करिष्यति। तत्रैव बिहार विधानसभा परिसरे शताब्द स्मृत्युद्यानस्य नामकरणमपि करिष्यति। सहैव कल्पतरुवृक्षमपि उद्याने आरोपयिष्यति यस्मिन् 250 औषधीयगुणान्विताः पादपाः आरोप्यमाणाः सन्ति। महाराष्ट्रस्य मुख्यमंत्री एकनाथ शिंदे उपमुख्यमंत्री देवेन्द्र फडणवीसः च गढ़चिरौली जनपदस्य
अरमोरी तालुकायां वैनगंगा नदी सेतोः जलौघस्थितेः निरीक्षणं कृतवन्तौ। जनपदाधिकारी संजय मीणा, आरक्षी अधीक्षकः अंकित गोयलः जलस्तरस्य विवरणं उपायांच प्रस्तुतवान्। महाराष्ट्रे गतदिनेभ्यः सततं वृष्ट्या गढ़चिरौली जनपदस्य विभिन्न क्षेत्रेषु जलौघस्थितिः जायते। मुंबई महानगरे आगामिदिनेभ्यः अतिवृष्टेः समाह्वानं संसूचितमस्ति। देशस्य नैकेषु स्थलेषु वृष्टिजलप्लवस्य दुस्थितयः। गुजरात, महाराष्ट्र, तेलंगाना, मध्यप्रदेशैः साकं अनेकेषु प्रदेशेषु लक्षाधिकाः जनाः दुष्प्रभाविताः सन्ति। महाराष्ट्रस्य मुख्यमंत्रिणा गढ़चिरौली क्षेत्रे जलप्लवस्य स्थितिः निरीक्षिता अस्ति। तत्रैव असमप्रदेशे जलप्लवे न्यूनता दृष्टिंगता। भारतीय आरक्षी कोषेण अंतरराष्ट्रीय व्यापारे रूप्यकाणां सन्निवेशाय नूतन दिङ्निर्देशाः प्रख्यापिताः सन्ति। केन्द्रीयाधिकोषेण सोमवासरे विज्ञप्त्या संसूचितं यत् देयकायात निर्यात इत्येतेषां सन्निवेशाय रूप्यकेषु वित्तदानाय अनुमतिः प्रदत्ता अस्ति। भारतदेशे अधिकृत वणिकाधिकोषेषु एतस्यै सुविधायै वोस्ट्रो अकाउंट इत्यस्य कृते व्यवस्था अस्ति। देश विशेषेण सह व्यापारे एतस्य आवश्यकता भवति। भारतदेशे आयात निर्याताभ्यां विशेष लेखेषु रूप्यकेणैव वित्तदानस्य सुविधा भविष्यति। भारतीयारक्षिकोषस्य एषः निर्णयः रूस यूक्रेन देशयोर्मध्ये प्रवर्तमाने संघर्षकाले उद्घोषितः। एतस्मिन् काले निखिले हि विश्वे मुद्रा संपीडनस्थितिः वर्तते। डॉलर इति मुद्रां प्रति भारतीय मुद्रा 43.97 इति न्यूनांकस्तरे अस्ति। भाजपाध्यक्षः जेपी नड्डाः ह्यः दलस्य राष्ट्रीय महासचिवैः उपवेशनं कृतवान्। एतस्मिन् उपवेशने सः संघटनात्मक गतिविधीनां अन्वीक्षणं कार्यक्रमेषु विस्तरेण च चर्चाम् अकरोत्। उत्तर प्रदेश संस्कृत संस्थानेन गुरुपूर्णिमायाः पूर्वसंध्यायां सोमवासरे लखनऊ नगरस्य हजरतगंज स्थिते यशपाल सभागृहे सेवानिवृत्त संस्कृताध्यापकानां सम्माननं कृतम्। एतस्मिन् अवसरे उत्तर प्रदेशस्य पर्यटन संस्कृति मंत्री जयवीर सिंहः सेवानिवृत्तेभ्यः शिक्षकेभ्यः स्मृतिचिह्न प्रदाय सम्माननं कृतवान्। एतस्मिन् अवसरे तेन उक्तं भारतीयतायाः परिचायकम् अस्ति संस्कृतम्। एषा संस्कृत भाषा अस्माकं प्राचीन संस्कृतेः गौरवभूता अस्ति। वैदेशिकाक्रमणकारिभिः एतत् नष्टं कर्तुं प्रयतितमासीत्, परं संस्थानमेतत् संस्कृतभाषायाः उत्थानाय सततं कार्यरतमस्ति। एतस्मिन् अवसरे शर्मापणि इति संस्कृतनाटकस्य प्रस्तुतिः अपि अभवत्। अद्य गुरुपूर्णिमा पर्वणि अवसरे दिनद्वयपूर्वमेव अत्र ये सेवानिवृत्त शिक्षकाः सन्ति तेषां सम्माननं जातम्। अत्र उत्तरप्रदेश सर्वकारस्य पर्यटन एवं संस्कृति मंत्री महाभागा श्रीमन्तः जयवीर सिंह महोदय समागतः। ते सेवानिवृत्त शिक्षकाणां कृते सम्माननं दत्तवन्तः। अत्र उत्तरप्रदेश संस्कृत संस्थानस्य अध्यक्षः डॉक्टर वचस्पति मिश्र महाभागा, निदेशकः पवन कुमार, प्रमुख सचिवः जितेन्द्र कुमार महोदय, एते सर्वे उपस्थिताः आसन्। अत्र एषा योजना अस्ति के ये संस्कृतस्य कार्यं कुर्वन्तः सन्ति श्रेष्ठाः शिक्षकाः तेषां समग्रे विश्वे पुनः पुनः सम्माननं भविष्यति। अत्र एषा योजना अस्ति सम्माननं पुनः पुनः भवेत्। सर्वकारः अपि इच्छति कि संस्कृतस्य कार्यं वर्धेत्, संस्कृतस्य सम्भाषणं, संस्कृतकक्षा सञ्चालनं, संस्कृतस्य बहुविध कार्याणि भवेयुः, तेषां कृते एते संस्कृत सेवानिवृत्त शिक्षकाः एव योग्याः सन्ति। अतः प्रमुख सचिव महोदयेन उक्तं एतेषाम् अपि अत्र संयोजनं भवेत्। श्रीलंकायाः मुख्य विपक्षिदलेन समागी जाना बालवेगया इत्यनेन सर्वसम्मत्या सुनिश्चितं यत् साजित प्रेमदासा अंतरिम राष्ट्रपतिपदाय नामांकनं करिष्यति। सूचनानुसारं एसजेबी दलेन कथितमस्ति यत् संसदीय समूहस्य उपवेशने दलसचिवः रंजीत मद्दुमा बंडारा एतस्य आशयस्य प्रस्तावं प्रस्तुतवान्। अथ दलस्य अध्यक्षः फील्ड मार्शल शरद फोनसेका प्रस्तावं समर्थितवान्।
अवधेयं यत् उक्तदलस्य पार्श्वे संसदि प्रायः 50 सांसदाः सन्ति। संसदि विजयं समीहते चेत् 13,100 सांसदानां समर्थनस्य आवश्यकता भविष्यति। अत्रांतरे विपक्षदलनेता साजित प्रेमदास उक्तवान् यत् सः मातृभूमेः रक्षणाय देशस्य अर्थव्यवस्थायाः निर्माणाय च तत्परः अस्ति। अवधेयं यत् श्रीलंकायाः राष्ट्रपतिः गोतबाया राजपक्षे शनिवासरे उद्घोषितवान् यत् सः आर्थिक राजनीतिक अस्थिरतायाः संकटकाले जुलाई मासस्य 13 तिथौ राष्ट्रपतिपदात् त्यागपत्रं प्रदास्यति इति। संयुक्त राष्ट्र संघेन श्रीलंका देशे गभीरार्थिक संकट कारणेन आततिम परिलक्ष्य श्रीलंकायां सुचारु रूपेण वैध प्रशासनाय सत्ता स्थानांतरणस्य आह्वानं कृतम्। श्रीलंका देशे संयुक्त राष्ट्रस्य विस्थायी समन्वयक हाना सिंगर हेमडी अवोचत यत् वर्तमानार्थिक संकटम आलक्ष्य वैध प्रशासनस्य आवश्यकता अस्ति यत् श्रीलंकां समर्थयितुं सर्वैः राष्ट्रियान्ताराष्ट्रियैः हितधारकैः साकं संवदेत्। सिंगर हेमडी अग्रे अकथयत् संयुक्त राष्ट्रस्य श्रीलंका देशस्य स्थितौ दृष्टिः अस्ति, सः साहाय्यार्थं तत्परः। संयुक्त राष्ट्रस्य महासचिवस्य प्रवक्त्रा कथितं संयुक्त राष्ट्रं श्रीलंका जनेभ्यः अस्ति, सर्वे हितधारकाः संवादार्थम् आहूताः, येन हि प्रशासनस्य स्थानान्तरणं सुचारु रूपेण भवेत्। सितंबर मासस्य पंचम्यां तिथौ ब्रिटेन देशस्य नूतन प्रधानमन्त्रिणः घोषणा भविष्यति। प्रधानमन्त्री पदस्य कृते 11 जनैः स्वीयाभ्यर्थना प्रस्तुता अस्ति। भारत इंग्लैंड देशयोर्मध्ये अद्यारभ्य त्रयाणां द्वन्द्वानां एकदिवसीया श्रृंखला प्रारप्स्यते। द्वयोर्दलयोर्मध्ये प्रथमः द्वन्द्वः ओवल नगरे क्रीडिष्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलं भूयात्।